कान्तमालम् अङ्गे कृता किल विभोगिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमत्रपा प्रणयितानि गतगतानि मालादृशोर्मधुकरीव महोद्वलेया सा मे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदविभ्रमदानदर्श मानन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निशिलगमैषणवीक्षणार्थम् इन्दीवरोदर सहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दः मानन्दकन्तमनिमेषमनन्दतन्त्रम् आवेकरस्थितगणीरिकपक्ष्मनेत्रम् पूज्यै भवेन्मम भुजङ्गशयाङ्गनायाः कालाम्बुदालिललितोरसिकैटभारे दारादरे स्फुरति या कटिदङ्गनेव मातः समस्तजगतां महनीयमूर्ति भद्राणि मे दिशतु भार्गवनन्दनायाः पापन्दरे मुरजितसितकौस्तुभेया हारावळीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यवासिमधिमादिनि मन्मदेन मय्यापते तदनिहमन्दरमीक्षणार्थम् मन्दारसञ्चमकरालय कन्यकायाः दद्योदयानुपवनो द्रविणाम्बुदारा मस्मिन्न किञ्चन विहङ्गशिशौ विशन्ने दुष्कर्म कर्ममपनीय चिराय दूरम् नारायण प्रणयनी नयनाम्बुवाः इष्टाविशिष्टमतयोऽपि यया दयार्द्रा दृष्टा श्रीविष्टपदं सुलभं भवन्ते दृष्टे प्रहृष्टकमलोदर दीप्तिरिष्टाम् पुष्टे कृषेश मम पुष्करविष्टरायाः देवतेति गरुडध्वज सुन्दरीति शाकाम्बरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्मै नमस्ते भुवनैकगुरौ स्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्नै नमोऽस्तु रमणीयगुणार्णवायै शक्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नाडीकनिबननयायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु शोभामृतसोदरायै नमोऽस्तु नारायणवल्लभायै
निजनयने सरोजहस्ते धवलकरां शुभगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी रसीरमाढ्यम् कनककुम्भमुखावसृष्टा स्वग्राहिणी विमलचारुजलमृताङ्गी प्रातर्नमामि जगतां जननीमशेषा लोकादिनाथगृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मामकिञ्चनानां प्रथमं पादमकृतिं दयायाः बिल्वाटवी मध्यरसरोजे सहस्रपत्रे सुखसन्निविष्टाम् अष्टापदां बरुहपाणिपद्मां सुवर्णवर्णां प्रणमामि लक्ष्मीं कमलासनपाणिनाटे लिखितामक्षरपङ्क्तिमस्य जन्तोः परिमार्जय मातरङ्घ्रीणते धनिकद्वारनिवासदुःखदोग्रीम् अम्बोरुहं जन्मगृहं भवत्याः वक्षस्थलं भर्तृगृहं मुरारेः कारुण्यतः कल्पय पद्मवासे लीलागृहं मे हृदयारविन्दम् स्तुवन्ति ये स्तुतिभिरमो विदन्वहम् त्रयीमयीं त्रिभुवनमातरं रमां गुणातिगां गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः भवन्ति ते भुवि बुधभाविताशयाः